ॐ नमो भगवते वासुदेवाय। ॐ विश्वं विष्णुर्वषटकारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंह पुस्त्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुर्भूतादिनिधिरव्यः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टस्तविरो ध्रुवः अग्राय शाश्वतकृष्णो लोहिताक्ष प्रतर्दनः प्रभूत श्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षः कृतज्ञः प्रतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवा असंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः वृषाकतिरमेयात्मा सर्वयोगविनिसृतः वसुरस्मनात् सत्य समात्मा संहितः समः अमोघ कुण्डलीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्यूहः चतुर्द्रष्टः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदारिजः अणघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देशवपुः नेयात्मा महादिद्रक् महेश्वासो महीभर्ता श्रीनिवास सताङ्गति अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदक्षिणः सन्धाता सन्निमानस्थिरः अजो दुर्मर्शनश्शास्ता विश्रुतात्मा सुरार्यः गुरुरगुरुत्तमो धामः सत्यसत्यपराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदार्दिः अग्रणिर्ग्रामणि श्रीमान् न्यायो नीता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः असंवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुगुरुः सत्कर्ता सत्कृतः साधुर्जन्मरनारायणो नरः असङ्ख्येयो प्रमेयात्मा भीष्टशिष्टकृच्छुचि सिद्धार्थ सिद्धसङ्कल्प सिद्धिद सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तस्मृतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रुद्धस्वष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः आमृतांशुद्भो भानुशशबिन्दुसुरेश्वरः औषधै जगतस्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनोडलः कामः कामकृतान्तः कामः कामप्रदप्रभुः युगादिकृदिगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नौशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुररादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरभृत् मर्दिरुद्धो रुद्धात्मा महाशोगरुध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुरदामोदरसः महीधरो महाभागो वेगवानमिताशनः उद्भक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गणो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो पररदि परमस्पष्टस्तुष्टपुष्टसुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनः परमेष्टि परिग्रहः उग्रस्संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिरनक्षत्री क्षमक्षाम समीहणः यज्ञैजो महेजश्च क्रतुस्सत्रं सताङ्गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदसरत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः सोंशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः
धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवव्रद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतवृतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोम पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारस्सात्वतां प्रतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्बो निद्रणन्तात्मा महोदधिशयोऽन्तकः अजो महारस्वाभाव्योजिता मित्रप्रमोदनः आनन्दोनन्दनोनन्द सत्यधर्मातिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदिनीपतिः श्रीपदश्रीदशाध्यक्षो महाशङ्गः कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्योगविरोगहणो गुप्तश्चक्रगदाधरः वेदाश्वाङ्गोचितकृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो लक्षपुष्कराक्षो महामणाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुदनवाखण्डपरशुर्दारुणो दैनप्रदः धीस्पृक्सरदृग्व्यासो वाचस्पतिर्यो निजः त्रिसामासामगसाम निर्वाणं वेषजं विशक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिः परायणम् शुभाङ्गशान्तिदसृष्टा कुमुदः कुवलेशयः गोहितो गोपतिरगोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिरज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्चिन्न संशयः उद्दीर्ण सर्वतश्चक्षुर्णीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान्नचितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिया हरिः कामदेवः कामकालः कामिकान्तकृतागमः अनिर्देशो पुरुविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः सव्यसप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरेता पुण्यः पुण्यकीर्तिर्नामयः मनोजकीर्तकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो दुश्रेष्ठ सन्निवासस्यामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो द्रप्तो दुर्धरोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एकोनैकसवक्तः किं यत्तदपदमनुत्तमम् लोकबन्धुरलोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमशून्यो धृता क्षीरश्चलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधक् सुमेधा मेधजो धन्य सत्यमेधाधराधरः तेजोरिशोदितिधरः सर्वशस्त्रप्रतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्युगश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शिवाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभसुलोचनः अर्को वायुषणशृङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दर कुन्द परजन्यः पावनो निलः अमृताशोमृतपु सर्वज्ञ सर्वतोमुखः सुलभ सुरत सिद्ध शत्रुजिच्छत्रुतापणः न्यग्रोधोदुम्बरोषत्तश्चाणुरान्द्रनिषूदनः सहस्रार्चि सप्तजीः सप्तेधा सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः अनुर्वृत्तुशस्तूलो गुणधृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारवृतैतो योगी योगीश सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियार्होर प्रियकृत्प्रीतिवर्धनः विहासगतिरज्योति सुरुचिरौतभुविभुः रविर्विरोचन सूर्य सवितारविलोचनः अनन्तो दुभुगभोक्ता सुखदो नैकजोर्जः अनिर्विन्न सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिल कपिलव्यः स्वस्ति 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 दक्षिणः हरोद्रः कुण्डली चक्री विक्रमयोजित शासनः शब्दातिक शब्दस शिशिर शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिनौवरः विद्वत्तमो वीतभयः पुण्यत्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भो लक्ष्मी सुवीरोचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगसत्पथाचारः प्राणदः प्रणवपणः प्रमाणं प्राणनिलयं प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भस्वस्तुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञप्रद्यज्ञप्रद्यज्ञि यज्ञभुग्यज्ञसाधनः यज्ञान्तप्रद्यज्ञगुह्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकी नन्दनस्रष्टा क्षितीशः पापनाशनः शङ्खवृन्नन्दकी चक्री शारङ्गन्वागदाधरः रथाङ्गपाहि रक्षोभ्यः सर्वः प्ररणायुधः ॐ नमः इति।